श्रीगणेशाय नमः। अथ शनिस्तोत्रम् विनियोगः। ओम अस्य श्री शनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुभछन्दः शनैश्चरप्रीत्यर्थं पाठे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री शनैश्चरस्तोत्रम् अथ नवग्रहस्तोत्रम् ध्यानम्। ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहा शान्तिकरा भवन्तु। ओम श्री आदित्यादि नवग्रहेभ्यो नमः।
अथ स्तोत्रम् जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम् दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिम् हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलां तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास् तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः इति श्री वेदव्यासविरचितं नवग्रहस्तोत्रम् श्रीग्रहार्पणमस्तु। श्रीराहवे नमः। अथ राहुस्तोत्र विनियोगः। ओम अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे पाठे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्ज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगे सस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः द्वादशेतानि नामानि नित्यं यो नियतः पठेत्। जप्त्वा तु प्रतिमां रय्यां शीसजां मासु सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वानाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्या वदष्टोत्तरं शतम्। उत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वपापविनिर्वृत्य प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिते
सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक। गरलातिगरालस्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन। सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा। सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदितं स्तवराजमेतं। मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपात्रान्। सर्वे गृहा विषमगाः सुरतिप्रसन्नाः। ॐ श्रीराहवे नमः। अथ केतुस्तोत्रम् विनियोगः। ॐ अस्य श्री केतुस्तोत्रमहामन्त्रस्य वामदेवऋषिः अनुष्टुप्छन्दः। केतुर्देवता केतुप्रसादसिद्ध्यर्थे पाठे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद। सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः। तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः। पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः। सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा। नवमः कृत्तकण्ठश्च दशमः नरपीठगः। एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः। द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः। पर्वकाले पीडयन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः। पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थधान्ये विलिखेत षट्कोणं मण्डलं शुभं। पद्ममष्टदलं तत्र विलिख्येच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ। केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा ध्यानं केतुं वरप्रदं। ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां। कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः। तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। इति श्री केतुस्तोत्रम्। अथ शनिस्तोत्रम् विनियोगः। ॐ अस्य श्री शनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः। शनैश्चरप्रीत्यर्थं पाठे विनियोगः। दशरथ उवाच कोडोऽन्तको रौद्रमयोऽथ बभ्रुः।
कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री शनैश्चरस्तोत्रम् अथ नवग्रहस्तोत्रम्। ध्यानम्। ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ओम श्री आदित्यादि नवग्रहेभ्यो नमः। अथ स्तोत्रम्। जपाकुसुम संकासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्।
प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिम् हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलां तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास् तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः इति श्री वेदव्यासविरचितं नवग्रहस्तोत्रम् श्रीग्रहार्पणमस्तु। श्रीराहवे नमः। अथ राहुस्तोत्र विनियोगः। ओम अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप छन्दः राहुर्देवता राहु प्रसाद सिद्ध्यर्थे पाठे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्ज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगे सस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः द्वादशेतानि नामानि नित्यं यो नियतः पठेत्। जप्त्वा तु प्रतिमां रय्यां शीसजां मासु सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वानाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्या वदष्टोत्तरं शतम्। उत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वपापविनिर्वृत्य प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिते सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरालस्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य
सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा, सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदितं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपात्रान्, सर्वे गृहा विषमगाः सुरतिप्रसन्नाः। ॐ श्रीराहवे नमः। अथ केतुस्तोत्रम् विनियोगः। ओमस्य श्री केतुस्तोत्रमहामन्त्रस्य वामदेवऋषिः अनुष्टुप्छन्दः। केतुर्देवता केतुप्रसादसिद्ध्यर्थे पाठे विनियोगः। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थधान्ये विलिखेत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा ध्यानं केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत् इति श्री केतुस्तोत्रम्। अथ शनिस्तोत्रम् विनियोगः। ओमस्य श्री शनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चरप्रीत्यर्थं पाठे विनियोगः। दशरथ उवाच कोडोऽन्तको रौद्रमयोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय।
नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री शनैश्चरस्तोत्रम् अथ नवग्रहस्तोत्रम्। ध्यानम्। ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ओम श्री आदित्यादि नवग्रहेभ्यो नमः। अथ स्तोत्रम्। जपाकुसुम संकासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं
छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलां तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास् तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः इति श्री वेदव्यास विरचितं नवग्रहस्तोत्रम् श्रीग्रहार्पणमस्तु। श्रीराहवे नमः। अथ राहुस्तोत्र विनियोगः। ओम अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप छन्दः राहुर्देवता राहु प्रसाद सिद्ध्यर्थे पाठे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्ज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगे सस्तीक्ष्णदष्टः क्रूरकर्माग्रहाधिपः द्वादशेतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रय्यां शीसजां मासु सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वानाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्या वदष्टोत्तरं शतम् उद्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम् सर्वपापविनिर्वृत्य प्राञ्जलिः प्रणतो नरः राहो करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिते सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरालस्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदितं स्तवराजमेतम् मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपात्रान् सर्वे गृहा विषमगाः सुरतिप्रसन्नाः। ॐ श्रीराहवे नमः।
अथ केतुस्तोत्रम् विनियोगः। ओमस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुभ छन्दः। केतुर्देवता केतुप्रसाद सिद्ध्यर्थे पाठे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद् गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीडयन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थधान्ये विलिखेत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा ध्यानं केतुं वरप्रदम् ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनम्। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। इति श्री केतुस्तोत्रम्।